वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। इदानीं श्रीमदानन्दवर्धनाचार्य विरचित ध्वन्यालोकस्य पाठाः आरभ्यन्ते। छात्राणां सर्वेषां कृते स्वागतम्। ध्वन्यालोकनामके अस्मिन् काव्यशास्त्रीये ग्रन्थे श्रीमदानन्दवर्धनाचार्यः काव्यस्य कश्चन आत्मा अस्ति, स च आत्मा ध्वनिः भवति इति नूतनम् एकं सिद्धान्तं समाविष्करोति। आनन्दवर्धनात् पूर्वं परमपि साहित्यशास्त्रे बहवः आचार्याः स्वकीयान् सिद्धान्तान् प्रतिष्ठापितवन्तः। एते च सिद्धान्ताः काव्यशास्त्रसम्प्रदायाः इति प्रसिद्धाः सन्ति। एतेषु सम्प्रदायेषु 6 सम्प्रदायाः अत्यन्तं प्रसिद्धाः वर्तन्ते। ते च सम्प्रदायाः एवं सन्ति: रससम्प्रदायः, अलङ्कारसम्प्रदायः, रीतिसम्प्रदायः, ध्वनिसम्प्रदायः, वक्रोक्तिसम्प्रदायः, औचित्यसम्प्रदायश्चेति। एतेषु सम्प्रदायेषु आनन्दवर्धनाचार्येण उपस्थापितः ध्वनिसम्प्रदायः अलङ्कारशास्त्रस्य इतिहासे मध्यमणिन्यायेन विराजते। यथा एकस्मिन् हारे यद्यपि बहवः मणयः भवन्ति, तथापि मध्यमणिः यथा सर्वेषामपि आकर्षकं भवति, सर्वेषां दृग्गोचरं भवति, अन्यमणीनाम् अपेक्षया मध्यमणिः प्राधान्यं भजते। तथैव काव्यशास्त्रीयग्रन्थेषु ध्वनिसम्प्रदायः नाम ध्वन्यालोकग्रन्थः, पुनः 6 सम्प्रदायेषु ध्वनिसम्प्रदायः वर्तते मध्यमणिन्यायेन। अत एव साहित्यशास्त्रस्य छात्राणां कृते अयं ध्वनिसम्प्रदायः अत्यन्तं महत्त्वपूर्णः वर्तते। तत्र ध्वन्यालोकग्रन्थस्य अध्ययनात् प्राक् तस्य ग्रन्थस्य कर्ता आनन्दवर्धनः, तस्य विषये किञ्चित् पश्यामः। ध्वन्यालोकस्य वस्तुतः 4 उद्योताः सन्ति। अस्मिन् ग्रन्थे 3 अंशाः कारिका, वृत्तिः, उदाहरणञ्चेति। एतत् सर्वमपि आनन्दवर्धनः एव रचितवान् इति हेतोः सः ध्वनिकारः इति कथ्यते। ध्वन्यालोकग्रन्थे कारिकासु ध्वनिविषयकाः सिद्धान्ताः सूत्ररूपेण प्रतिपादिताः सन्ति। वृत्तयः व्याख्यानभूताः। उदाहरणानि प्राचां कवीनाम् आगृहीतानि। कानिचित् स्वकीयानि अपि सन्ति। कानिचन उदाहरणानि स्वकीयान्येव दत्तानि आनन्दवर्धनेन। तत्रापि बहूनि उदाहरणानि प्राकृतपद्यानि सन्ति। इदं प्रथमतया अनेन आचार्येणैव प्राकृतपद्यानि स्वकीयग्रन्थे
उदाहरणरूपेण प्रदर्शितानि इति विशेषोऽपि अत्र वर्तते। कारिकाभिः वृत्तिभिः उदाहरणैश्च इति त्रिविधेन उपकरणेन आनन्दवर्धनाचार्यः ग्रन्थे ध्वनिमेव सर्वात्मना काव्यात्मतया प्रकाशयति। अत एव असौ ध्वनिकारः इति उच्यते। केषाञ्चन मतेन कारिकाकारः अन्यः वृत्तिकारश्च अन्यः। ध्वन्यालोकस्य लोचनटीकायां श्रीमदभिनवगुप्तपादाः कारिकाकारं वृत्तिकारं च भिन्नेन शब्देन अभिददति बहुत्र। कारिकाकारस्य कृते मूलग्रन्थकृदिति वदन्ति, वृत्तिकारस्य च कृते ग्रन्थकृत् इति शब्दं प्रयुनक्ति। एवमेव सहृदयमनःप्रीतये इति ध्वन्यालोकस्य प्रथमकारिकाभागं सहृदयानाम् आनन्दो मनसि लभतां प्रतिष्ठाम् इति तद्वृत्तिवाक्यं च अवलम्ब्य केचन वदन्ति यत् कारिकाकारः सहृदयो नाम कश्चिदन्य एव, वृत्तिकारश्च आनन्दवर्धनः तस्मात् भिन्न एव इति। किन्तु भारतीयसमीक्षापरम्परायां वृत्तिकारः आनन्दवर्धन एव, स एव कारिकाकारोऽपि वर्तते इति निर्भ्रान्तं स्वीक्रियते। अत्र अस्मिन् विषये अभिनवगुप्तपादानां भाषाशैली, कारिकाकारस्य प्रथमकारिकाभागः सहृदयमनःप्रीतये इत्यादि यदस्ति तद्व्याकरोत् सहृदयोदयलाभहेतोः आनन्दवर्धन इति प्रथिताभिधानः इति वृत्तिकारस्य अन्तिमपद्योत्तरार्धं च कारिकाकारवृत्तिकारयोः ऐक्यसमर्थनेन व्याख्यायते। तस्मात् आनन्दवर्धन एव स्वयं कारिकाकारोऽपि वृत्तिकारोऽपि अस्ति इति स एव ध्वनिकार इति अभिधीयते। अग्रिमपाठे वयम् आनन्दवर्धनाचार्यस्य देशः, कालः, कृतयः, तस्य वैशिष्ट्यम् इत्यादि विषयान् पश्यामः।